समासस्य उत्तरसूत्रेण कृत्तथितसमासाश्च इति सूत्रेण समासस्य प्रातिपदिकसंज्ञा न क्रियते न विधीयते अपि तु तत्र नियम एव क्रियते। नियमः क्रियते नियमस्वरूपम् एवं संघाते यत्र पूर्वभागः पदं तस्य भवति तर्हि तस्य प्रातिपदिकसंज्ञा भवति तर्हि समासस्यैव इति। यत्र संघाते समुदाये पूर्वभागः पदं तत्र प्रातिपदिकसंज्ञा भवति तर्हि समासस्यैव इति तत्र नियमः क्रियते। तस्य प्रयोजनमपि उक्तं तेन वाक्यस्य न इति। वाक्यस्य प्रातिपदिकसंज्ञा न भवति। एवञ्च समासरूपस्य वाक्यस्य समासस्य प्रातिपदिकसंज्ञा नियमार्थं यत्र संघाते प्रातिपदिकसंज्ञा भवति तर्हि समासस्यैव इति नियमार्थमेव तत्र समासग्रहणं। तथा च समासग्रहणस्य विधित्व अभावात् उत्तरसूत्रेण प्रातिपदिकसंज्ञा अस्तु इति वक्तुं न शक्यते इति। न च कृत्तथित इति सूत्रे समासग्रहणात् तत्संज्ञेति वाच्यं। तस्य नियमार्थतायाः भाष्यकृतैव प्रतिपादितत्वात् अन्यथा सिद्धिं विना नियम अयोगात्। किञ्च यदि अनेन सूत्रेण अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति सूत्रेण समासस्य प्रातिपदिकसंज्ञा न सिद्ध्यति तर्हि उत्तरसूत्रे समासग्रहणं नियमार्थं न स्यात्। कुतः सिद्धे सत्यारम्भो नियमाय इत्युच्यते। तदेव अत्र अन्यथा सिद्धिं विना नियमत्वं न उपपद्यते। सिद्धे सत्यारम्भो नियमाय इत्युच्यते। अतः अन्यथा सिद्धिं विना नियमत्वं न भवति। तथा च कृत्तथितसमासाश्च इति सूत्रे समासग्रहणं नियमार्थम् इति यदि स्वीकर्तव्यं तर्हि पूर्वसूत्रेण एव तस्य प्रातिपदिकसंज्ञा वक्तव्या। तस्य प्रातिपदिकसंज्ञा अस्ति इति वक्तव्यं। यदि अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति सूत्रेण एव प्रातिपदिकसंज्ञा सिद्ध्यति तदानीमेव उत्तरसूत्रे सिद्धे सत्यारम्भो नियमाय इति तस्य नियमार्थत्वं वक्तुं शक्यते। यदि पूर्वसूत्रेण तत्र अर्थवत्वाभावात् समासस्य अर्थवत्वाभावात् पूर्वसूत्रेण तस्य प्रातिपदिकसंज्ञा नास्ति तर्हि अत्र तस्य आवश्यकता वर्तते। एवञ्च आरम्भस्य आवश्यकता वर्तते। नियमार्थत्वं न सिद्ध्यति। अतः समासस्य प्रातिपदिकसंज्ञा सिद्ध्यर्थं तस्य अर्थवत्वम् आवश्यकम्। अर्थवत्वे सत्ये एव पूर्वसूत्रेण अर्थवदधातुरप्रत्ययप्रातिपदिकमिति सूत्रेण समासस्य प्रातिपदिकसंज्ञा सिद्ध्यति इति। एवञ्च प्रातिपदिकसंज्ञा सिद्धिः कस्य प्रयोजनम्? अर्थवत्वस्य प्रयोजनं। समासे अर्थवत्वं किमर्थम् इति चेत् प्रातिपदिकसंज्ञा सिद्धिः समासस्य प्रातिपदिकसंज्ञा सिद्धिः अर्थवत्वस्य प्रयोजनम्। अन्यथा सिद्धिं विना नियम अयोगात्। अत एव राज्ञपुरुषो देवदत्तः पचति इत्यादि वाक्यस्य न प्रातिपदिकसंज्ञा। राज्ञः पुरुषः देवदत्तः पचति। राज्ञः पुरुषो भवति देवदत्तः सः पचति। राज्ञपुरुषः देवदत्तः पचति इति वाक्यस्य किं नास्ति? प्रातिपदिकसंज्ञा नास्ति। तदेव तत्र उक्तं संघाते पूर्वभागः पदं तर्हि समासस्यैव प्रातिपदिकसंज्ञा। तस्य प्रयोजनम् उक्तं तेन वाक्यस्य न। सिद्धान्तकौमुद्यां तत्र समासग्रहणनियमार्थम् इत्युक्त्वा तत्र नियमस्वरूपं नियमस्य प्रयोजनं च उक्तं। यत्र संघाते पूर्वभागः पदं तत्र चेत् भवति तर्हि समासस्यैव। तत्र प्रातिपदिकसंज्ञा भवति तर्हि समासस्यैव। किं प्रयोजनं तेन वाक्यस्य? न।
वाक्यस्य प्रातिपदिकसंज्ञा नास्ति। अतः राज्ञपुरुषः देवदत्तः पचति इत्यादौ वाक्यस्य प्रातिपदिकसंज्ञा नास्ति। किञ्च मूलकेनोपदंशम् अन्य उदाहरणम् उच्यते। मूलकेनोपदंशम् इत्यादेश्च न प्रातिपदिकत्वम्। मूलकेन उपदंशं तत्र तस्य कृदन्तत्वं मूलकेनोपदंशम् इत्यत्र मूलकेन इति कारकं कृद्ग्रहणे कारकपूर्वस्यापि ग्रहणं कृद्ग्रहणे कारकपूर्वस्यापि ग्रहणम् इत्युक्तत्वात् मूलकेनोपदंशम् इत्यस्य कृदन्तत्वं वर्तते। कृदन्तत्वे सति कृतथितसमासश्च इति प्रातिपदिकसंज्ञा स्यात्। परन्तु मूलकेनोपदंशं भुङ्क्ते इत्यस्य मूलकेनोपदंशम् इत्यस्य तथितान्तत्वेपि तस्य वाक्यत्वात् तत्र प्रातिपदिकसंज्ञा न भवति। न केवलं समासविषये अन्यत्रापि वाक्यस्य समुदायस्य प्रातिपदिकसंज्ञा भवति तर्हि समासस्य एव। अतः कृदन्तविषयेपि समुदायः भवति तर्हि तत्र प्रातिपदिकसंज्ञा न स्यात्। मूलकेनोपदंशम् इत्यत्र उपदंश इत्येतत् तत्र कृदन्तत्वं। मूलकेन इति करणकारकं तत्र कारकपूर्वस्य कृदन्तस्यापि कृदन्तेन ग्रहणं वर्तते इति तत्र कृतथितसमासश्च इति सूत्रेण प्रातिपदिकसंज्ञा प्राप्तिः। परन्तु वाक्यस्य न इत्युक्तत्वात् तत्रापि प्रातिपदिकसंज्ञा न भवति। मूलकेन उपदंशम् इत्यादेश्च न प्रातिपदिकत्वम्। किञ्च समासे शक्ति अस्वीकारे शक्यसम्बन्धरूप लक्षणायाः अपि असम्भवेन अर्थवत्वस्यापि असम्भवेन सर्वथा प्रातिपदिकत्व अभाव एव निश्चितः स्यादिति स्वाद्यनुत्पत्तौ आपदन्न प्रयुञ्जीत इति भाष्यात् समस्तप्रयोग विलय आपत्तेः। किञ्च समासे शक्ति अस्वीकारे समुदाये समासे शक्तिः न स्वीक्रियते चेत् शक्यसम्बन्धस्य लक्षणायाः अपि असम्भवेन। अत्र नैयायिकानां प्रश्नः स्यात्। समासे शक्तिः मास्तु। पूर्वोक्तरीत्या लक्षणया तत्र अर्थवत्वं वर्तते। लक्षणया अर्थवत्वात् राज्ञः पुरुषः इत्यत्र राजसम्बन्ध्यभिन्नपुरुषः इति लक्षणया स्वीक्रियते। तथा च तत्र लक्षणया अर्थवत्वात् अर्थवदधातुरप्रत्ययप्रातिपदिकमिति सूत्रेण प्रातिपदिकसंज्ञा सिद्ध्यति इति चेत् लक्षणापि तत्र न भवति। कुतः? शक्तिः स्वीकृता। शक्त्यां स्वीकृतायां यदि तत्र अनुपपत्तिः वर्तते, अन्वयानुपपत्तिः वा तात्पर्यानुपपत्तिः वा वर्तते, तत्र एव लक्षणस्वीकारः। अत्र शक्तिः नास्ति इति प्रथममेव उक्तं। शक्तिः नास्ति तर्हि तत्र किं वक्तुं न शक्यते, लक्षणस्वीकारोऽपि न शक्यते इति। किञ्च समासे शक्ति अस्वीकारे शक्यसम्बन्धरूपलक्षणायाः शक्यसम्बन्धो लक्षण इति नैयायिकानां लक्षणं वर्तते। शक्यसम्बन्धो लक्षण शक्ति भिन्नत्वे सति तेन सह सम्बन्धस्यैव शक्त्या सम्बन्धस्यैव किं भवति, लक्षणा भवति। अत्र तु शक्तिः नास्ति तर्हि शक्यसम्बन्धा लक्षणा वर्तते इति वक्तुं न शक्यते। एवञ्च शक्त्या तत्र अर्थवत्वं न स्यात्, लक्षणयापि तत्र अर्थवत्वं न स्यात्। एवं समासस्य शक्त्या लक्षणया वा अर्थवत्व अभावे
അഭാവേന ലാക്ഷണികാർത്ഥവത്വസ്യാപി അസംഭവേന സർവഥാ പ്രാതിപതികത്വ അഭാവ ഏവ ഭവതി. സർവഥാ അർത്ഥവത്വ അഭാവാത് ശക്തിയാവ ലക്ഷണയാവ അർത്ഥവത്വ അഭാവാത് സമാസസ്യ പ്രാതിപതികത്വം ഏവ ന സ്യാത്. പ്രാതിപതികത്വ അഭാവേ സതി തസ്മാത് സുബുൽപത്തിഃ ന സ്യാത്. തദപി സ്മർത്തവ്യം. രാജരംഗസ പുരുഷാസു ഇതി സ്ഥിതേ സമാസോ ഭവതി. സമാസസ്യ പ്രാതിപതികസംജ്ഞായാം സുബോ ലുക്ക് ഭവതി. രാജപുരുഷ ഇതി സ്ഥിതി. തത്ര സമുദായാത് പുനഃ സുബി. സമുദായസ്യ പ്രാതിപതികത്വം സമുദായസ്യ പ്രാതിപതികത്വേ സതി തസ്മാത് പുനഃ സുബി രാജപുരുഷഃ ഇതി രൂപം. यदि समुदायस्य अर्थवत्वं नास्ति तर्हि समुदायस्य प्रातिपदिकत्वं न स्यात्. इदानीं समुदायस्य अर्थवत्वं नास्ति, समासस्य अर्थवत्वं नास्ति इत्युच्यते तर्हि समासस्य प्रातिपदिकत्वं न स्यात्. प्रातिपदिकत्वाभावे तस्मात् स्वादिप्रत्ययः न स्युः. स्वादिप्रत्ययाभावे पदत्वं न स्यात्. आपदस्य अप्रयोगः इति समस्तप्रयोगस्य विलय एव स्यात्. समस्तानां प्रयोग एव न स्यात्. समस्तशब्दानां प्रयोगः असाधुरेव स्यात् इति महान् दोषः इति. तथा च समासानन्तरं पुनः प्रातिपदिकसंज्ञा वक्तव्या. तत्रापि प्रातिपदिकसंज्ञा आवश्यकी. तत्र किम् आवश्यकम्? अर्थवत्वम् आवश्यकम् इति ध्येयम्. किञ्च समासे शक्ति अस्वीकारे शक्यसम्बन्धरूपलक्षणायाः अपि असम्भवेन लाक्षणिकार्थवत्वस्यापि असम्भवेन सर्वथा प्रातिपदिकत्व अभाव एव निश्चितः स्यात् इति स्वाद्यानुल्पत्तौ स्वाद्युल्पत्तिः न स्यात्. आपदन्न प्रयुञ्जीत इति भाष्यात् समस्तप्रयोग विलय आपत्तिः. समस्तशब्दस्य प्रयोग एव स्यात्. प्रयोगः असाधुः स्यादिति दोषः. एवञ्च वैयाकरणैः इदानीम् उक्तं भवति समासस्य शक्तिः स्वीकर्तव्या. समासे शक्तिः वर्तते इति अवश्यं स्वीकर्तव्यम् इति. तदानीम् अपरः पूर्वपक्षः. अथ तिप्तश्च इत्यतः तीत्यारभ्य ञोसुप् इति पकारेण तिप् प्रत्याहारो भाष्यसम्मतः. तत् पर्युदासेन अधिप् प्रातिपदिकम् इत्येव सूत्रेताम्. ततः समासश्च इति सूत्रं नियमार्थम् अस्तु. किं सूत्रद्वयेन इति सुप्तिगन्धभिन्नं प्रातिपदिकम् इत्यर्थात् समासस्यापि सा स्यादिति समासश्च इत्यस्य नियमार्थत्वं सुलभम् इति चेत् सत्यम्. प्रत्येकं वर्णेषु संज्ञावारणाय अर्थवद इत्यस्य आवश्यकत्वेन समासे अव्याप्तिः तदवस्थैव. तथा च प्रातिपदिकसंज्ञारूपकार्यमेव अर्थवत्वम् अनुमापयति. समासः अर्थवान् प्रातिपदिकत्वात् यन्न अर्थवद तन्न प्रातिपदिकम् अभेदविवक्षायां भूसत्तायाम् इत्याद्यनुकरणवत् इति सिद्धान्तितम्. अथ नैयायिकैः एवमुच्यत. तिप् इत्यनेन न केवलं तिप् प्रत्ययस्य ग्रहणम् अपि तु तिप्तश्चित्यारभ्य ङि ओस सुप् इति पर्यन्तं प्रत्याहारः. तिप्तश्चि सिद्धस्थ मिप्वस्मस् तादांश धासाधां इट्वहि महिं स्वौजसमोक्ष इत्यारभ्य अन्ते सुप् इति पकारेण प्रत्याहारः. तथा च सुप् इत्यनेन तिपादिप्रत्ययानां स्वादिप्रत्ययानां च ग्रहणं भवति.
तिप्प इत्यनेन तिप्प तसचि इत्यादि प्रत्ययानां सुवौजस इत्यादि सुबं च ग्रहणं भवति। एवं केन उक्तं? किं तत्र प्रमाणम् इति चेत् पकारेण तिप्प प्रत्याहारः भाष्यसिद्धः इति। एवं प्रत्याहारः वर्तते। तिप्तश्चित्यत्र तिप्प इत्यारभ्य न्योसुप्प इति पकारेण सह तिप्प इति प्रत्याहारः वर्तते इति भाष्यसम्मतः इत्युच्यते। तत्र भाष्यसम्मतिः कथम् इति चेत् अस्मिन्नेव सूत्रे अर्थतथातुरप्रत्ययप्रातिपदिकम् इति सूत्रे एव अप्रत्ययः इत्येतत् पर्युदासो वा प्रसज्यप्रतिषेधो वा इति संशयः जातः। तत्र उक्तं पर्युदास एव इति। एवं तदानीम् उक्तम् अप्रत्यय इति चेत् अप्रत्यय इति चेत् प्रत्यय इति चेत् अभित् अधिङ् अधिङ् प्रतिषेधो वक्तव्यः अधिङ् प्रतिषेधो वक्तव्यः इत्युक्त्वा तत्र अप्रत्ययः इति प्रसज्यप्रतिषेधो वा पर्युदासो वा इति संशये पर्युदास एव इति स्थापितं। तदानीं च अप्रत्ययः प्रातिपदिकम् इत्युच्यते। तर्हि आदिप्प प्रतिषेधो वक्तव्यः इति। आदिप्प प्रतिषेधो वक्तव्यः। आदिपः प्रातिपदिकसंज्ञा प्राप्नोति, तस्य प्रतिषेधो वक्तव्यः इत्युक्तम्। आदिप वक्ष्यामि। तत्र उदाहरणं च दत्तं काण्डे कुड्ये इति। काण्डे इति उदाहरणम् उक्तं। काण्डशब्दस्य सप्तमी एकवचनं काण्ड इति स्थिते आद्गुणः इति सूत्रेण गुणे काण्डे इति रूपं। तत्र तिप् अधिपोः एकादेशे कृते अन्तादिवद्भावेन अधिप् प्राप्नोति इत्युक्तं भाष्यकारेण। तिप् अधिपोः एकादेशे कृते पूर्वान्तवद्भावेन अधिप् भवति इत्युच्यते। तत्र कः अधिप् कः तिप् इति संशयः। तत्र उच्यते काण्डे इत्यत्र काण्ड इति प्रातिपदिकं तद् तिप् न भवति। ई प्रत्ययस्य काण्डशब्दे आकारेण सह गुणो जातः। तथा च ई प्रत्ययः तिप्। ई प्रत्ययः सप्तमी एकवचनप्रत्ययः तिप्। तस्य कथं तिप्त्वं भवति? पूर्वोक्त प्रत्याहारस्वीकारादेव सप्तमी एकवचनं भवति। ई प्रत्ययः ङी ओसुप् ङी प्रत्ययः। तस्य ङी प्रत्ययस्य तिप्त्वं वर्तते इति भाष्यकारेण उक्तं। तिप्त्वं वर्तते। तर्हि तिप्प इत्यनेन तिपां सुपां च ग्रहणं तादृशप्रत्याहारे एव भवति इति वक्तव्यं। तदनन्तरं तत्र एवं च काण्ड इति अधिप् ई इति तिप् तयोः गुणे कृते काण्डे इति रूपं। गुणस्य पूर्वान्तवद्भावेन पूर्वान्तवद्भावेन किं भवति? पूर्वान्तवद्भावेन अधिप् स्यात्। काण्ड इति अधिप् ई इति प्रत्ययः तिप् तयोः गुणः कृतः। तयोः गुणे कृते तत्र पूर्वान्तवद्भावेन पूर्वान्तः काण्ड इत्येतत् अधिप् भवति। पूर्वान्तवद्भावेन अधिप् स्यात्। पूर्वान्तवद्भावेन अधिप् स्यात् तर्हि तस्य प्रातिपदिकसंज्ञा प्राप्नोति। काण्डे इत्यत्र अवयवभूतस्य काण्ड इत्यस्य किं प्राप्नोति? प्रातिपदिकसंज्ञा प्राप्नोति। तद्वारणाय किं वक्तव्यम्? अधिप् ग्रहणं कर्तव्यम् इत्युक्तम्। अधिप् ग्रहणं कर्तव्यम्।
अधिप् प्रातिपदिकं भवति इति वक्तव्यम्। अधिग्रहणं कर्तव्यम्। तत्र कैयडेन उक्तं ति प्रत्ययादारभ्य ञोसुप् इति पर्यन्तं प्रत्याहारः भवति तिप् इति तत्र कैयडेन स्पष्टमुक्तम्। उद्योते नागेशेनापि उक्तम् अधिप् प्रातिपदिकमिति सूत्रं कर्तव्यम् इति। अधिप् प्रातिपदिकमिति सूत्रं कर्तव्यम् इति नागेशेनापि उक्तम्। एवञ्च भाष्यकारस्य कैयडस्य नागेशस्य च प्रामाण्यं वर्तते कुत्र? तिप् इत्यनेन प्रत्याहारस्य ग्रहणं भवति। तीत्यारभ्य ञोसुप् इति पर्यन्तं प्रत्याहारस्य ग्रहणं भवति इति स्पष्टं भवति। एवं चेत् वक्ष्यमाणरीत्या अर्थः अस्तु इति। अथ तिप्तश्च इत्यतः तीत्यारभ्य ञोसुप् इति पकारेण तिप् प्रत्याहारो भाषसिद्धः पूर्वोक्तरीत्या सिद्धः। तत्पर्युदासेन तत्पर्युदासं तिप् प्रत्याहारः सिद्धः। तत्पर्युदासेन न तिप् अधिप् तथा च अधिप् प्रातिपदिकम् इति सूत्रं कर्तव्यम् इति। तत्पर्युदासेन अधिप् प्रातिपदिकम् इत्येव सूत्रताम्। अधिप् प्रातिपदिकमिति सूत्रं कर्तव्यम्। तदनन्तरं समासश्च इति सूत्रं कर्तव्यम्। अधिप् प्रातिपदिकं समासश्च इति सूत्रद्वयम्। इदानीं तु अर्थवद् अधातुरप्रत्ययप्रातिपदिकं कृत्तद्धितसमासश्च इति गुरुभूतं सूत्रद्वयं वर्तते। गुरुभूतं सूत्रद्वयं वर्तते। तयोः स्थाने लाघवेन अधिप् प्रातिपदिकं समासश्च इति उच्यते। अधिप् प्रातिपदिकं समासश्च अधिप् प्रातिपदिकं भवति। को अर्थः? अधिगन्धम् असुबन्धं च तिङन्तस्य सुबन्धस्य च प्रातिपदिकत्वं नास्ति। अतिङ् प्रातिपदिकं तेन शुभोऽपि ग्रहणं तथा च अधिगन्धस्य प्रातिपदिकत्वम् असुबन्धस्यापि प्रातिपदिकत्वं तिङन्तस्य सुबन्धस्य वा किं नास्ति प्रातिपदिकत्वं नास्ति इत्येवं रीत्या अर्थः सिद्ध्यति। तदपर्युदासेन अधिप् प्रातिपदिकम् इत्येव सूत्रेताम्। ततः समासश्च इति सूत्रं नियमार्थम् अस्तु। किं नियमार्थमस्तु वक्ष्यामि। किं पुनः सूत्रद्वयेन इति। किं पुनः सूत्रद्वयेन इत्यस्य गुरुभूतेन इदानीमपि सूत्रद्वयम् अस्ति। अधिप् प्रातिपदिकं समासश्च इत्युक्तावपि तत्र किं वर्तते? सूत्रद्वयं वर्तते। तथा च किं सूत्रद्वयेन इत्यस्य गुरुभूतेन सूत्रद्वयेन कोऽर्थः? किं प्रयोजनम् इति चोद्याशयः। तथा च गुरुभूतं सूत्रद्वयं मास्तु। अर्थवदधातुरप्रत्ययप्रातिपदिकं कृत्तद्धितसमासश्च इति सूत्रद्वयं मास्तु। अधिप् प्रातिपदिकं समासश्च इत्येव सूत्रद्वयम् अस्तु। सुप्तिङन्तभिन्नं प्रातिपदिकम् इत्यर्थात् समासस्यापि सा स्यादिति वारणाय समासश्च इति नियमार्थम्। कोऽर्थः? अधिप् प्रातिपदिकम् इत्यस्य सुप्तिङन्तभिन्नं प्रातिपदिकम्। अधिप् इत्यनेन सुबन्धस्य तिङन्तस्य च ग्रहणं तथा च अधिप् प्रातिपदिकम् इत्यस्मात् सुबन्धं तिङन्तं च वर्जयित्वा अन्येषां प्रातिपदिकसंज्ञा इति सिद्ध्यति। सुबन्धं असुबन्धं सुबन्धं तिङन्तं च वर्जयित्वा प्रातिपदिकत्वं तथा च सुबन्धस्य तिङन्तस्य च प्रातिपदिकसंज्ञा नास्ति। तेन प्रकृते किं प्रयोजनं? समासः सुबन्धो वा न भवति तिङन्तो वा न भवति। समासानन्तरं सुबः लुक् सुबः लुकि कृते राजपुरुष इत्येव शब्दः। राजपुरुषशब्दस्य सुबन्धत्वं वा नास्ति तिङन्तत्वं वा नास्ति। अतः तस्य
सुबन्धत्वं वा नास्ति, तिङन्तत्वं वा नास्ति, अतः तस्य पूर्वसूत्रेण एव केन सूत्रेण अधिङ् प्रातिपदिकम् इति सूत्रेण एव प्रातिपदिकसंज्ञा सिद्ध्यति। न अधिङ् अधिप् प्रातिपदिकम् इति पूर्वसूत्रेण एव प्रातिपदिकसंज्ञा सिद्ध्यति। तदनन्तरम् उच्यते समासश्च इति। समासश्च प्रातिपदिकसंज्ञः स्यात्। तत्सूत्रं नियमार्थं। कुतः? पूर्वमेव अधिप् प्रातिपदिकम् इत्यनेनैव समासस्य प्रातिपदिकसंज्ञायां सिद्धायां समासश्च इति उत्तरसूत्रं व्यर्थम्। उत्तरसूत्रस्य वैयर्थ्यात् समासश्च इति सूत्रस्य वैयर्थ्यात् तत्सूत्रं नियमार्थं भवति। समासस्यैव प्रातिपदिकसंज्ञा इति। समासस्यैव तेन सूत्रेण प्रातिपदिकसंज्ञा इति। अर्थात् संघाते पूर्वभागः पदं तर्हि समासस्यैव तेन वाक्यस्य न इति पूर्वोक्तं सर्वं तत्र भवति। इदानीं किम् उक्तं भवति? अत्र अर्थवदधातुरप्रत्ययप्रातिपदिकं कृत् तद्धितसमासाश्च इति सूत्रद्वयं वर्तते। तयो गुरुभूतं सूत्रद्वयं वर्तते। तयोः स्थाने अधिप् प्रातिपदिकं समासश्च इति लघुभूतं सूत्रद्वयम् अस्तु। समासश्च इत्यस्य अर्थं वयं जानीमः। अधिप् प्रातिपदिकम् इत्यस्य को अर्थः इति चेत् न तिप् अधिप्। तिप् इत्यनेन तिङन्तस्य सुबन्धस्य च ग्रहणम्। अधिप् इत्यनेन तिङन्तस्य सुबन्धस्य च ग्रहणं। तत् कथम् इति चेत् तिप् इत्यनेन न केवलं तिप् प्रत्ययस्य ग्रहणम् अपि तु तिप्तश्चित्यारभ्य ङोस्सुप् इति पर्यन्तं प्रत्याहारः। प्रथमं तिप्तश्चित्यादि सूत्रं, तदनन्तरमेव सौजसमुट् सूत्रम्। अतः प्रत्याहारः उपपद्यते। तिप् इत्यस्मात् आरभ्य ङोस्सुप् इति सुप् पर्यन्तं प्रत्याहारः। एवञ्च सुबन्धं तिङन्तं च वर्धयित्वा इत्यर्थः सिद्ध्यति अधिप् प्रातिपदिकम् इत्यनेन। अधिप् प्रातिपदिकम् इत्युक्ते सुबन्धं तिङन्तं च वर्जयित्वा इत्यर्थः सिद्ध्यति। एवञ्च सुबन्धतिङन्तयोरभावे तस्य प्रातिपदिकत्वं सिद्ध्यति। समासः सुबन्धो तिङन्तो वा न भवति। समासस्य तत्र प्रत्ययानां लुकि समासस्य सुबन्धत्वं वा तिङन्तत्वं वा नास्ति। अतः सुप्तिङ् भिन्नस्य समासस्य पूर्वसूत्रेण एव अधिप् समासः इति पूर्वसूत्रेण एव प्रातिपदिकसंज्ञा सिद्ध्यति। तदनन्तरं समासश्च इति सूत्रं व्यर्थम्। समासश्च इति सूत्रस्य वैयर्थ्यात् समासश्च इति सूत्रं नियमार्थं भवति। समासस्य सूत्रं नियमार्थं भवति। नियमः पूर्वोक्त एव, यत्र संघाते पूर्वभागः पदम् इत्यादि। एवञ्च किम् उक्तं भवति? समासस्य नियमार्थत्वं वक्तव्यं। तदर्थं पूर्वसूत्रेण एव समासस्यापि प्रातिपदिकसंज्ञा वक्तव्या। तदर्थं प्रातिपदिकस्य अर्थवत्वम् आवश्यकम् इति पूर्वम् उक्तं। तादृश अर्थवत्वं न आवश्यकम् इति। समासस्य अर्थवत्वम् आवश्यकम्। किमर्थं? समासस्य अर्थवत्वे सत्येव अर्थवदधातु इति सूत्रेण तस्य प्रातिपदिकत्वं सिद्ध्यति। तेन सूत्रेण प्रातिपदिकसिद्धे एव उत्तरसूत्रे समासः इति नियमार्थं भवति इत्यादिकम् उक्तं। परन्तु तन्न आवश्यकम्। कुतः? समासस्य नियमार्थत्वं अधिप् प्रातिपदिकं समासश्च इति सूत्रे कृतेपि अधिप् प्रातिपदिकम् इत्यनेन समासस्य प्रातिपदिकसंज्ञा सिद्ध्यति। पुनः क्रियमाणं समासश्च इति सूत्रं नियमार्थं भविष्यति। एवञ्च समासे शक्तिः मास्तु। समासस्य अर्थवत्वमपि मास्तु। अर्थवत्व अभावेपि न दोषः।
प्रातिपदिकसंज्ञा सिद्ध्यति उत्तरसूत्रे समासः नियमार्थश्च भवति इति भावः एवमुक्तं नैयायिकैः आदिप्यप्रातिपदिकमिति वक्ष्यते इति वैयाकरणानाम् एवं मतं वर्तते भाष्यकारसम्मत एव भवति एवञ्च भाष्यकारसम्मतपूर्वम् इदमुक्तं नैयायिकेन इत्येतत् सर्वं सत्यमेव इति पूर्वसूत्रम् इति समासश्च इति सूत्रं नियमार्थमस्तु किं सूत्रद्वयेन सुप्तिङन्तभिन्नं प्रातिपदिकम् इत्यर्थात् अधिप् प्रातिपदिकम् इत्यस्य सुप्तिङन्तभिन्नं प्रातिपदिकम् इत्यर्थात् समासस्यापि सा स्यात् सा प्रातिपदिकसंज्ञा स्यात् समासस्यापि प्रातिपदिकसंज्ञा स्यात् कुतः सुबन्धभिन्नत्वात् तिङन्तभिन्नत्वात् च तिङन्तभिन्नो भवति समासः सुबन्धभिन्नत्वं भवति सुबः लुप्तत्वात् सा स्यादिति समासश्च इत्यस्य नियमार्थत्वं सुलभम् इति चेत् सत्यं कुत्र सत्यम् इत्युच्यते अर्ध अङ्गीकारः अर्थाङ्गीकार एव सत्यशब्देन उच्यते तथा च भवदुक्तं सत्यमेव अङ्गीकर्तव्यमेव परन्तु इतः परमपि किञ्चित् वर्तते अतः पूर्णतया अङ्गीकर्तुं न शक्यते इति सत्य इत्यस्य अर्थः भवता उक्तं सत्यमेव तथापि इतः परमपि किञ्चित् वक्तव्यं वर्तते इत्यनेन सम्पूर्णम् अङ्गीकर्तुं न शक्यते इति अत्र किं वक्तव्यं स्यात् अर्थवत् अथ प्रातिपदिकस्य तत्र अर्थवत्वम् आवश्यकम् एव प्रातिपदिकस्य अर्थवत्वम् आवश्यकमेव अर्थवत्वस्य अपरं प्रयोजनम् अस्ति इति समासस्य अर्थवत्वम् आवश्यकमेव अर्थवत्वस्य अन्यत् प्रयोजनम् अस्ति इत्युच्यते अथवा समासे शक्तिः न स्यात् तर्हि तत्र अव्याप्तिः अर्थवत्वस्य अव्याप्तिः स्यादेव इति प्रत्येकं वर्णेषु संज्ञावारणाय अर्थवत् इत्यस्य आवश्यकत्वे समासे अव्याप्तिः तदवस्थैव तथा च अस्तु प्रत्येकं वर्णेषु संज्ञावारणाय अर्थवत् इत्यस्य आवश्यकत्वेन अर्थवत् अथादुरप्रत्ययप्रातिपदिकम् इति सूत्रे यद्यपि अधिप् प्रातिपदिकमिति वक्तुं शक्यते तथापि अर्थवत् अथादुरप्रत्ययप्रातिपदिकमिति आवश्यकम् अर्थवत् पदं तत्र आवश्यकम् अर्थवतः एव प्रातिपदिकत्वं वक्तव्यम् अर्थवतः एव प्रातिपदिकत्वं वक्तव्यं किं प्रयोजनं प्रत्येकं वर्णेषु संज्ञावारणाय प्रत्येकं वर्णेषु संज्ञावारणाय धनं वनम् इत्यादि उच्यते तत्र धकार नकारादिरूप वर्णेषु प्रातिपदिकत्व वारणाय अर्थवत् प्रातिपदिकम् इति वक्तव्यम् अर्थवदेव प्रातिपदिकम् अर्थवत्वे सत्येव प्रातिपदिकत्वम् इति वक्तव्यम् धनं वनम् इत्यादौ प्रत्येकं प्रातिपदिकसंज्ञायां नकारस्य तत्र धनशब्दे नकारस्य प्रातिपदिकसंज्ञा स्यात् नकारस्य प्रातिपदिकसंज्ञायां तत्र पदत्वं स्यात् तथा च नलोपप्रातिपदिकान्तस्य इति सूत्रेण तस्य लोपः स्यात् नलोपप्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य नकारस्य लोपः स्यात् इति प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य नकारस्य लोपः स्यात् तथा च नकारस्य प्रातिपदिकत्वे नकारस्य लोपापत्तिः तत्र नकारस्य लोपापत्ति वारणाय केवलनकारस्य प्रातिपदिकत्वं नास्ति इति वक्तव्यम् केवलप्रातिपदिकस्य
കേവലനകാരസ്യ പ്രാതിപതികത്വം നാസ്തി ഇതി കഥം വക്തും ശക്യത്തെ? നകാരസ്യ അർത്ഥവത്വം നാസ്തി ഇത്യത ഏവ വക്തും ശക്യത്തെ. അർത്ഥവത്വേ സത്യേവ പ്രാതിപതികത്വം, നകാരസ്യ അർത്ഥവത്വം നാസ്തി, അതः നകാരസ്യ പ്രാതിപതികത്വമപി നാസ്തി. പ്രത്യേകം വർണ്ണാനാം അർത്ഥവത്വം നാസ്തി ഇത്യാദി ഭാഷ്ये പസ്പശാനികേ ഉക്തമേവ വർത്തते. അതः നകാരസ്യ അർത്ഥവത്വം നാസ്തി, നകാരസ്യ അർത്ഥവത്വ അഭാവാത് നകാരസ്യ പ്രാതിപതികത്വമപി നാസ്തി, പ്രാതിപതികത്വ അഭാവാത് തത്ര നലോപः ന ഭവതി. एवञ्च धनं वनम् इत्यादौ नलोपवारणाय तत्र नकारस्य प्रातिपदिकत्वं नास्ति इति वक्तव्यं. प्रातिपदिकत्ववारणाय च प्रातिपदिकस्य अर्थवत्वम् आवश्यकम्. अर्थवत्वे सत्येव प्रातिपदिकसंज्ञा भवति इति वक्तव्यम्. एवञ्च यद्यपि युष्माभिः यदुक्तम् अधिप् प्रातिपदिकम् इत्यनेन इष्टसिद्धिः भवति इत्युक्तं, तथापि तेन सर्वमिष्टं न सिद्ध्यति. धनं वनमित्यादौ नकारलोप बाधनाय प्रातिपदिकत्व बाधनाय अर्थवत्वे सत्येव प्रातिपदिकत्वमिति वक्तव्यं. तथा च अर्थवत्पदम् आवश्यकमेव इति. तथा च प्रातिपदिकसंज्ञा प्रत्येकं वर्णेषु संज्ञावारणाय अर्थवत् इत्यस्य आवश्यकत्वेन समासे अव्याप्तिः, समासे अव्याप्तिः, समासस्य अर्थवत्वं न स्यात् इति पूर्वोक्तरीत्या समासस्य किमस्त्येव, समासे अव्याप्तिः अस्त्येव. समासस्य प्रातिपदिकत्वं न स्यात्, समासस्य अर्थवत्वाभावे, समासस्य अर्थवत्वाभावे समासस्य प्रातिपदिकत्वं न स्यात् इति अव्याप्तिः अस्त्येव. तथा च प्रातिपदिकसंज्ञारूपकार्यमेव अर्थवत्वम् अनुमापयति. प्रातिपदिकसंज्ञारूपकार्यमेव अर्थवत्वम् अनुमापयति. प्रातिपदिकत्वम् अस्ति इत्येतदेव अर्थवत्वम् अस्ति इत्यत्र कारणं भवति इति. प्रातिपदिकत्वम् अस्ति इत्यनेन किं सिद्ध्यति? अर्थवत्वम् अस्ति इति सिद्ध्यति. प्रातिपदिकत्वम् अस्ति इति हेतोः तत्र किमस्ति? अर्थवत्वमपि अस्ति इति सिद्ध्यति. व्याप्तिः अत्र उच्यते. प्रातिपदिकसंज्ञारूपकार्यमेव अर्थवत्वम् अनुमापयति. समासः अर्थवान् इति साध्यं. समासः अर्थवान् प्रातिपदिकत्वात्, प्रातिपदिकत्वात् इति हेतुः. समासः अर्थवान् प्रातिपदिकत्वात्. यन्न अर्थवत् तन्न प्रातिपदिकम् इति व्यतिरेकव्याप्तिः उच्यते. यन्न अर्थवत् तन्न प्रातिपदिकम्. यस्य अर्थवत्वं नास्ति तस्य प्रातिपदिकत्वमपि नास्ति. अभेद अन्वयपक्षे भूसत्तायाम् इत्याद्यानुकरणवत्. अस्माभिरुक्तमेव तत्. भू इति धातुः, तस्य अनुकरणं भवति भूसत्तायाम् इत्यत्र विद्यमानः भूशब्दः. अनुकार्यानुकरणयोः अभेदविवक्षायां भू इत्येतत् भू इति धातुरेव भवति. अतः तत्र धातुत्वात् अत्रापि धातुत्वं स्यात्. अतः तत्र प्रातिपदिकत्वादिकं न स्यात् इत्यादि उक्तं. तद् व्यतिरेकव्याप्त्या उदाहरणम् उच्यते. अभेदविवक्षापक्षे भूसत्तायाम् इत्याद्यानुकरणवत् इति. एवञ्च समासः अर्थवत् इति साध्यं. तत्र किं कारणं? प्रातिपदिकत्वात् इति हेतुः. प्रातिपदिकत्वात् इति हेतुः. यत्र यत्र प्रातिपदिकत्वं तत्र तत्र अर्थवत्वम् इति अन्वयव्याप्तिः न स्वीक्रियते. यत्र यत्र प्रातिपदिकत्वं तत्र तत्र अर्थवत्वम् इति अन्वयव्याप्तिः अत्र न उच्यते. अपि तु यत्र अर्थवत्वं नास्ति तत्र प्रातिपदिकत्वमपि नास्ति इति व्यतिरेकव्याप्तिरेव उच्यते. तादृशव्यतिरेकव्याप्तौ उदाहरणम् अभेदविवक्षापक्षे भूसत्तायाम् इत्याद्यानुकरणवत् इति. अन्वयव्याप्तिः
कुतो न उच्यते इति चेत् अव्ययानां निपातादीनाम् अव्ययानां प्रातिपदिकत्वं वर्तते स्वाद्युल्पत्तिश्च वर्तते तदनन्तरम् अव्ययादाप्सुपः इति तत्र लुक् भवति अतः तेषां प्रातिपदिकत्वं वर्तते परन्तु तेषाम् अर्थः नास्ति द्योत्यर्थे एव वर्तते तथा च यदि अत्र अन्वयव्याप्तिः स्वीक्रियते चेत् यत्र यत्र प्रातिपदिकत्वं तत्र तत्र अर्थवत्वम् इति वक्तव्यं स्यात् तन्न युज्यते अव्ययानां प्रातिपदिकसंज्ञा वर्तते अव्ययानाम् अर्थवत्वं तु नास्ति अतः अन्वयव्याप्तिः न उक्तः अपि तु व्यतिरेकव्याप्तिरेव उक्तः एवञ्च किम् इदानीं सिद्धं समासस्य अर्थवत्वं वर्तते समासे शक्तिः स्वीकरणीय एव तदानीमेव समासस्य प्रातिपदिकसंज्ञा सिद्ध्यति प्रातिपदिकसंज्ञा सिद्धावेव तस्मात् स्वाद्युल्पत्तावेव पदत्व अभावे समासप्रयोग एव न स्यात् समासानां प्रयोगसाधुत्वमेव न स्यात् तत्र नैयायिकैः प्रथममुक्तं कृत्तथितसमासस्य इत्यनेन प्रातिपदिकत्वम् अस्तु इति तस्य निषेधः कृतः तदनन्तरम् उक्तम् अधिप् प्रातिपदिकमित्यनेन प्रातिपदिकत्वम् अस्तु इति तस्य निषेधो न कृतः तथापि वर्णेषु प्रातिपदिकत्ववारणाय अर्थवत्वम् आवश्यकमिति उक्तम् अर्थवत्वम् आवश्यकमित्यतः अर्थवदधातुरप्रत्ययप्रातिपदिकम् इत्येव इति सूत्रमस्तु अर्थवदधातुरप्रत्ययप्रातिपदिकमिति सूत्रमस्तु समासस्य प्रातिपदिकसंज्ञार्थं तस्य अर्थवत्वम् आवश्यकम् अर्थवत्वम् आवश्यकम् अर्थवत्वसिद्ध्यर्थं समुदाये समासे शक्तिः स्वीकरणीयः इति एतावत्पर्यन्तम् उक्तं भवति अथ यत्तु पदार्थः पदार्थेनेति वृत्तस्य विशेषणयोगो न इति वचनद्वयेन ऋद्धस्य इत्यादि विशेषणान्वयो न भवति तत्तु समासे एकार्थीभावे स्वीकृते अवयवानां निरर्थकत्वेन विशेषण अन्वय असम्भवात् फलितार्थपरम् अस्माकं युष्माकं तु अपूर्ववाचनिकमिति गौरवम् इत्यग्रे वक्ष्यते अग्रे वक्ष्यमाणस्य कार्यस्य अत्र सूचना क्रियते अथ नैयायिकैः लक्षणा स्वीक्रियते इति आरम्भः तत्र लक्षणास्वीकारस्य प्रयोजनं तैः उक्तं किं प्रयोजनम् उक्तं राजपुरुष इत्यादौ राजसम्बन्धी इत्यर्थः राजसम्बन्ध एव पदार्थः एवं च राजशब्दः पदार्थ एकदेशः अतः तत्र ऋद्धादिशब्दानाम् अन्वयो न भवति इत्यादिकं लक्षणास्वीकारस्य प्रयोजनत्वेन नैयायिकैः उक्तं पदार्थः पदार्थेन अन्वयति इत्युक्तत्वात् ऋद्धस्य राज्ञः पुरुषः इत्यादि विशेषणयोगः न भवति इत्यादिकं कस्य प्रयोजनं लक्षणास्वीकारस्य प्रयोजनत्वेन नैयायिकैः उक्तम् अस्माभिरुच्यते वैयाकरणेन उच्यते तद् न लक्षणास्वीकारस्य प्रयोजनम् अपि तु एकार्थीभावस्य समासे एकार्थीभावः सामर्थ्यत्वेन स्वीक्रियते एकार्थीभावरूपस्य सामर्थ्यस्य प्रयोजनमेव समासानन्तरं वृत्त्यनन्तरं विशेषणं न भवति विशेषणसहितस्य वृत्तिः न भवति पदार्थः पदार्थेनैव अन्वयति इत्यादिकं कस्य प्रयोजनं सामर्थ्यस्य प्रयोजनम् एकार्थीभावस्य प्रयोजनम् एकार्थीभावेन उक्तं सर्वं सिद्ध्यति वैयाकरणपक्षे एकार्थीभावस्वीकारेण एकार्थीभाव इति क्षिप्रत्ययान्तः इत्युक्तम् एवम् अनेकार्थानां पदानां
ഏകാർത്ഥീഭാവः ഉച്യത്തെ. തത്ര തത്ര യദ്യത് ആവശ്യകം തത്സർവം കേന ഏകത്വേന ഏകത്വേന കേന സിദ്ധ്യതി ഏകാർത്ഥീഭാവേന സിദ്ധ്യതി. അതः एवं ഏകാർത്ഥീഭാവേന സിദ്ധസ്യ കാര്യസ്യൈവ തത്ര വചനരൂപേണ പാഠः ദൃശ്യത്തെ. പദാർത്ഥപദാർത്ഥേന അന്വേതി വിശിഷ്ടസ്യ വൃത്തിः ന ഭവതി വൃത്തൗ വിശേഷണയോഗः നാസ്തി ഇത്യാദികം ഇത്യാദി വചനാനി കേനൈവ സിദ്ധഃ ഏകാർത്ഥീഭാവേനൈവ സിദ്ധഃ. നൈയായികാനാം മതേതു തേഷാം വചനരൂപേണ പാഠः ആവശ്യകः. അസ്മാകं തു വൈയാകരണാനാം മതേതു ഇദം സർവം ഏകാർത്ഥീഭാവേന സിദ്ധഃ. അതः വിശിഷ്യവചനം ന ആവശ്യകം. നൈയായികാനാം തു വിശിഷ്യവചനം ആവശ്യകം. അതः ലക്ഷണസ്വീകാരേണ തേഷാം നിരാസഃ. അസ്മാകं തു ന ആവശ്യകം. അതः ലക്ഷണസ്വീകാരേണ നിരാസോപി നാവശ്യകः. ഏതാദൃശം വചനം വൈയാകരണാനാം മതേ നാവശ്യകം ഇത്യതः ഏകാർത്ഥീഭാവേനൈവ സിദ്ധം ഇത്യതः വചനാനാം ആവശ്യകത്വാത് തേഷാം നിരാസോപി നാവശ്യകः. നൈയായികാനാം മതേതു വ്യപേക്ഷ एव വർത്തते. അവയവാനാമേവ അർത്ഥः വർത്തते. സമുദായസ്യ അർത്ഥः ന വർത്തते. അതः ഏകാർത്ഥീഭാവേന യദ്യത് സിദ്ധ്യതി തത് വ്യപേക്ഷാവാദിനാം മതേ ന സിദ്ധ്യതി. അതः തത്ര പൂർവോക്താനാം വചനാനാം ആവശ്യകത വർത്തते. തദ്വാരണായ ലക്ഷണ സ്വീക്രിയത്തെ. ലക്ഷണായാം തു വചനാനാം ന ആവശ്യകത്വം. തദ്വദേവ ഘനശ്യാമः ഇത്യാദവപി കഥാചിത് അത്ര പക്ഷേത. യത്തു പദാർത്ഥപദാർത്ഥേന ഇതി വൃത്തസ്യ വിശേഷണയോഗോ ന ഇതി വചനദ്വയേന ഋദ്ധസ്യ ഇത്യാദി വിശേഷണാന്വയോ ന ഭവതി തത്തു സമാസേ ഏകാർത്ഥീഭാവേ സ്വീകൃതേ അവയവാനാം നിരർത്ഥകത്വേന വിശേഷണ അന്വയ അസംഭവാത്. ഏകാർത്ഥീഭാവേന ഏത സർവം സിദ്ധം ഇത്യുക്തം. കഥം ഏകാർത്ഥീഭാവേന സിദ്ധ്യതി അവയവാനാം നിരർത്ഥകത്വാത്. അവയവാനാം നിരർത്ഥകത്വം അവയവാനാം അർത്ഥഃ ന വിദ്യത്തെ. സമുദായസ്യേവ വൃത്തേഃ ഏവ സമാസസ്യേവ അർത്ഥവത്വം വർത്തത്തെ. അവയവാനാം രാജ്ഞഃ പുരുഷഃ ഇത്യാദീനാം അർത്ഥവത്വം ന വിദ്യത്തെ. തത്ര ഭാഷ്യാദൗ അവയവാനാം അർത്ഥവത്വം ന വിദ്യത്തെ ഇത്യേതത് ജഹൽസ്വാർത്ഥായാമേവ വൃത്തൗ സംഭവതി. അജഹൽസ്വാർത്ഥായാം വൃത്തൗ അവയവാനാമപി അർത്ഥഃ സ്യാത് ഇത്യുച്യത്തെ. ഇതി പൂർവപക്ഷത്വേന ഉച്യത്തെ. അവയവാനാം അർത്ഥഃ നാസ്തി ഇത്യേതത് കുത്രൈവ സംഭവതി. ജഹൽസ്വാർത്ഥായാം വൃത്താവേവ സംഭവതി. അജഹൽസ്വാർത്ഥായാം വൃത്തൗ അവയവാനാം അർത്ഥസ്യ ത്യാഗഃ നാസ്തി. അതः അവയവാനാമപി അർത്ഥഃ വർത്തते. ഇതി ചേത് തത്ര ഉക്തം ഭാഷ്യകാരേണ ജഹൽസ്വാർത്ഥായാം അജഹൽസ്വാർത്ഥായാം അപി വൃത്തൗ സമുദായസ്യേവ അർത്ഥബോധകത്വം. ഇതി സമുദായസ്യേവ അർത്ഥബോധകത്വം അവയവസ്യ അർത്ഥബോധകത്വം നാസ്തി. അവയവാനാം അർത്ഥഃ അവയവസംവലിതഃ ഇത്യുച്യത്തെ. അവയവസംവലിത സമുദായാർത്ഥബോധഃ ഇത്യുച്യത്തെ. തഥാപി തത്ര സമുദായസ്യ അയമർത്ഥഃ ഇത്യേവ സിദ്ധാന്തഃ. അവയവാർത്ഥഃ തത്ര അസ്തു. തഥാപി സമുദായ ഏവ ശക്തിഃ സമുദായ ഏവ ശക്തിഃ സ്വീക്രിയത്തെ. സമുദായസ്യേവ അർത്ഥഃ. തത് കുത്ര ഉക്തം ഇതി ചേത് ഈദൂതൗ ച സപ്തമ്യർത്ഥേ ഇതി സൂത്രേ അഥവാ പൂർവദസ്യ അഥവാ മാ ഭൂത് പൂർവവദസ്യ ഇത്യുക്തം. വാപ്യാമശ്വഃ വാപ്യശ്വഃ ഇത്യത്ര വാപി ശബ്ദസ്യ പ്രഗൃഹ്യസംജ്ഞ വാരണായ അർത്ഥശബ്ദഃ ഇത്യുക്തം. കുത്ര അർത്ഥശബ്ദഃ?
ईदूदौ च सप्तम्यर्थे इत्यत्र अर्थशब्दः सप्तम्यां लुप्तायामपि सप्तम्याः अर्थः वर्तते इत्यादि कार्यम् उक्त्वा अन्ते उक्तं पूर्वपदस्य मा भूत् इति। तत्र उदाहरणमुक्तं वाप्यामश्वः वाप्यश्वः अत्र प्रगृह्यसंज्ञा मा भूत् इति। तदानीं पूर्वपक्षिणः संशयः जातः जहत्स्वार्थायामेव वृत्तौ एवं वक्तुं शक्यते, अजहत्स्वार्थायां वृत्तौ एवं वक्तुं न शक्यते इति पूर्वपक्षः जातः। तदानीं भाष्यकारेण उक्तं जहत्स्वार्थायाम् अजहत्स्वार्थायां सर्वत्रापि पूर्वपदस्य अर्थः न विद्यते, समुदायस्यैव अर्थः स्वीक्रियते इति। एवं च अवयवानाम् अर्थाभावात् अवयवानां निरर्थकत्वात् तत्र विशेषणयोगः न भवति। राज्ञः पुरुषः इत्यत्र राज्ञः इति पदस्य निरर्थकत्वात् तत्र विशेषणयोगः न भवति इति वैयाकरणानां मते विशेषणयोग अभावः स्वाभाविकः। नैयायिकानां मते तु व्यपेक्षास्वीकारात् पदानां प्रत्येकं प्रत्येकम् अर्थवत्वमस्ति, प्रत्येकं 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 प्रत्येकम् अर्थवत्वं स्वीक्रियते इत्यतः अवयवानाम् अर्थवत्वात् तत्र विशेषणयोगः स्यात्। विशेषणयोगाभावः लक्षणया सिद्ध्यति इति यदुक्तं तद् सत्यं भवति। प्रत्येकं वचनमपि नावश्यकं, प्रत्येकं वचनमपि आवश्यकं वर्तते नैयायिकानाम् इति। यत्तु पदार्थपदार्थेन इति वृत्तस्य विशेषणयोगो न इति वचनद्वयेन ऋद्धस्य इत्यादि विशेषण अन्वयो न भवति, तत्तु समासे एकार्थीभावे स्वीकृते अवयवानां निरर्थकत्वेन। एकार्थीभावे स्वीकृते एकार्थीभावः एकार्थ एवञ्च अवयवानां निरर्थकत्वेन विशेषणान्वय असम्भवात्। निरर्थकत्वेन विशेषणान्वयस्य सम्भव एव नास्ति, विशेषणान्वयः न सम्भवति इत्यतः फलितार्थकथनं वैयाकरणानां मते पूर्वोक्तं फलितार्थकथनं विशेषणयोगः नास्ति इत्यादिकं फलितार्थकथनम्। अस्माकं युष्माकं तु अपूर्ववाचनिकम् इति गौरवं। युष्माकं तु नैयायिकानां तु अपूर्वं वचनं कर्तव्यम् इति गौरवं। तादृशवचनं शास्त्रे वर्तते एव, परन्तु अस्माभिरुच्यते वचनं तत्र वर्तते। वैयाकरणानां मते तद् फलितार्थकथनमेव, फलितार्थकथनम् एव। नैयायिकानां मते तु अवश्यं वक्तव्यत्वं वर्तते इत्येव विशेषः। एतादृशवचनानि नास्ति इति न उच्यते। यत्तु प्रत्ययानां सन्निहितपदार्थगत स्वार्थबोधकत्वव्युत्पत्तिरिति तन्न उपकुम्भम् अर्धविपरीत्यादौ पूर्वपदार्थे विभक्त्यर्थान्वयेन व्यभिचारात्। मम तु प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्व व्युत्पत्तेः विशिष्ट उत्तरपदमेव प्रत्ययोत्पत्तेः विशिष्टस्यैव प्रकृतित्वात् विशिष्टस्यैव अर्थवत्वाच्च न दोषः। यत्तु प्रत्ययानां सन्निहितपदार्थ सन्निहितपदार्थगत स्वार्थबोधकत्वं कुत्र उक्तं? प्राप्तमुदकं यं सः प्राप्तोदक इत्यादौ प्राप्तशब्दे लक्षणा न स्वीक्रियते, उदकशब्दे लक्षणा स्वीक्रियते इत्युक्तं। तत्र कारणमुक्तं। कुतः उदकशब्दे लक्षणा स्वीक्रियते इत्यत्र कारणत्वेन इदमुक्तं। द्वितीया विभक्तिः तत्र वर्तते, तस्य अत्यन्तसमीपस्थं पदं भवति उदकशब्दः। अतः प्रत्ययार्थस्य कुत्र प्रत्ययार्थस्य कथम् अर्थः भवति? स्वप्रत्ययानां सन्निहितपदार्थगत स्वार्थबोधकत्वं, सन्निहितपदार्थगत स्वार्थबोधकत्वम्। अम्म इति द्वितीया प्रत्ययस्य सन्निहितं पदं भवति उदकमिति, तद्गत अर्थबोधकत्वं, तद्गत अर्थबोधकत्वमेव प्रत्ययस्य इति, तस्य व्यभिचारः वर्तते इति।
अत एव तत्र उदकपदे लक्षणा स्वीक्रियते इति उक्तं, परन्तु तत्र व्यभिचारः वर्तते. कुत्र व्यभिचारः वर्तते? उपकुम्भम् अर्धविपरीत्यादौ पूर्वपदार्थे विभक्त्यर्थ अन्वयेन. उपकुम्भम् अर्धविपली इत्यादौ पूर्वपदे विभक्तेरन्वयः. कुम्भस्य समीपम् उपकुम्भम् अव्ययं विभक्ति इत्यादि सूत्रेण समासः. कुम्भस्य समीपम् उपकुम्भम्. तत्र उपकुम्भम् इत्यस्य सुप्रत्ययः, सुप्रत्ययस्य अमादेशः. तस्य अमादेशस्य कुत्र अन्वयः भवति? अत्र पूर्वपदार्थे विभक्त्यर्थस्य अन्वयः उपकुम्भम् इत्युच्यते. तथा च प्रत्ययस्य अम्म इति प्रत्ययस्य कुम्भशब्दे अन्वयः उपकुम्भम् इति कुम्भशब्दे अन्वयः. उपशब्दे न अन्वयः. पूर्वपदार्थे विभक्त्यर्थ अन्वयेन. उपकुम्भम् अर्थविपली पिपल्याः अर्थम् अर्थविपली पिपल्याः अर्थम् पिपल्याः अर्थम् इत्यत्र एवञ्च तत्र पूर्वपदं पिपल्याः इति पिप्पली पदं. तत्र पिपल्याः अर्थम् अर्धपिप्पली इति पिप्पली शब्दे कस्य अन्वयः? प्रत्ययस्य अन्वयः. सन्निहित तन्न उपकुम्भम् अर्धपिप्पली इत्यादौ पूर्वपदार्थे विभक्त्यर्थस्य अन्वयेन व्यभिचारात्. एवञ्च समीपे पदे एव समीपस्थेन पदेन अन्वितम् अर्थम् एव प्रत्ययं बोधयति इत्यस्य व्यभिचारः तत्र वर्तते इति. पूर्वपदार्थे अन्वयः, उपपदार्थे अन्वयः, अर्थपदार्थे च अन्वयः. न तु कुम्भपदार्थे पिप्पलीपदार्थे च अन्वयः नास्ति. अर्थपिप्पली उपकुम्भम् इत्युक्तौ अत्र प्रत्ययः कस्य समीपं वर्तते? प्रत्ययस्य समीपं कुम्भं पिप्पली इति पदं वर्तते. तत्र तस्य अन्वयः नास्ति. किन्तु कुत्र एव अन्वयः? उप इत्यत्र अर्ध इत्यत्र च अन्वयः. पूर्वपदार्थे एव अन्वयः. कुतः? तत्र सामीप्यर्थस्य एव प्राधान्यम्, अर्थ इत्यर्थस्य एव प्राधान्यम्. अतः प्रत्ययस्य तत्र एव अन्वयः. न तु कुम्भपदार्थे पिप्पली शब्दार्थे च. तयोः तत्र समासे प्राधान्यं नास्ति. पिप्पल्याः अर्थम् इति अर्थस्य एव प्राधान्यं. कुम्भस्य समीपमिति सामीप्यस्य एव प्राधान्यम्. अतः तत्र एव प्रत्ययान्वयः. पिप्पली इत्यत्र कुम्भ इत्यत्र च अन्वयः नास्ति, यद्यपि समीपं वर्तते. उपकुम्भम् अर्धपिप्पली इति प्रत्ययस्य समीपं वर्तते कुम्भशब्दः पिप्पली शब्दार्थश्च, परन्तु तत्र अन्वयः नास्ति. अतः स्वसमीपवर्ति तेन अन्वयः भवति प्रत्ययार्थस्य इत्यत्र व्यभिचारः वर्तते. पूर्वपदार्थे विभक्त्यर्थ अन्वयेन व्यभिचारात्. मम तु नागेशस्य तु प्रत्ययानां प्रकृत्यर्थान्वित स्वार्थबोधकत्वं न समीपार्थानुगत अर्थबोधकत्वं. परन्तु प्रकृत्यर्थान्वित अर्थबोधकत्वं. प्रत्ययानां केवलम् अर्थबोधकत्वं नास्ति, प्रकृत्यर्थान्वित अर्थबोधकत्वमेव प्रत्ययानां वर्तते. मम तु प्रत्ययानां प्रकृत्यर्थान्वित अर्थबोधकत्वम् इति विल्पतेः. अत्र किं जायते? समास समुदायः. समुदायस्यैव अर्थवत्वं, समुदायस्यैव
പ്രാതിപതികത്വം സമുദായാദേവ പ്രത്യയഃ ഭവതി. അതഃ പ്രത്യയസ്യ കുത്ര അന്വയഃ? സമുദായേ ഏവ അന്വയഃ, നതു സമുദായേ ഏവ അന്വയഃ, നതു സമീപേവ പൂർവവദേവ ഇത്യാദി. മമ തു പ്രത്യയാനാം പ്രകൃത്യാർത്ഥാന്വിത സ്വാർത്ഥബോധകത്വ വ്യുത്പത്തേഃ വിശിഷ്ടോത്തരമേവ. വിശിഷ്ടോത്തരമേവ പ്രത്യയോൽപത്തേഃ കുത്ര? രാജപുരുഷ ഇത്യാദൗ. രാജന ങസ പുരുഷാസു ങസസു ഇത്യനയോഃ ലോപഃ. രാജപുരുഷ ഇത്യസ്യ പ്രാതിപതികത്വം തസ്മാത് സമുദായാത് പുനഃ സുപ്പ്. സമുദായാദേവ സുബുൽപത്തേഃ. രാജപുരുഷ ഇതി സമുദായാദേവ സുബുൽപത്തിഃ. സമുദായാദേവ സുബുൽപത്തേഃ വിശിഷ്ടോത്തരമേവ പ്രത്യോൽപത്തേഃ വിശിഷ്ടസ്യ പ്രകൃതിത്വാത്. വിശിഷ്ട ഉത്തരം സുബുൽപത്തിഃ. പൂർവം വിദ്യമാനം വിശിഷ്ടം രാജപുരുഷ ഇത്യേതത് തസ്യ പ്രാതിപതികത്വം അഥവാ പ്രകൃതിത്വം. തസ്യൈവ പ്രകൃതിത്വാത് വിശിഷ്ടസ്യൈവ അർത്ഥവത്വാത്. വിശിഷ്ടസ്യൈവ സമുദായസ്യൈവ അർത്ഥവത്വാത് പൂർവോക്തഃ ദോഷഃ നാസ്തി ഇതി. एवञ्च नैयायिकानां मते कथं भवति? नैयायिकानां मते प्रत्ययानां स्वसमीप अर्थगत वाचकत्वमेव. वैयाकरणानां मते तु प्रकृत्यर्थ अन्वित स्वार्थबोधकत्वं. प्रकृत्यर्थ अन्वित स्वार्थबोधकत्वं प्रत्ययस्य. एवञ्च राजपुरुषः इत्यत्र विद्यमानस्य सु इति प्रत्ययस्य प्रकृत्यन्वित स्वार्थबोधकत्वं. प्रकृतिगत स्वार्थबोधकत्वं. प्रकृतिः कः? राजपुरुष इत्येव प्रकृतिः. कुतः? राजपुरुषशब्दात् समुदायात् सुप्रत्ययः विहितः. एवञ्च समासस्थले समुदायात् प्रत्ययः विधीयते. अतः समुदायः अर्थवत्, समुदायः प्रकृतिः. तादृश समुदायार्थेन सह कस्य अन्वयः? प्रत्ययस्य अन्वयः इति. इत्यान्वयत्वात् न दोषः. किञ्च राजपुरुषादौ राजपदादेः सम्बन्धिनी सम्बन्धेव लक्षण न आद्यः. राज्ञः पुरुषः इति विवरण विरोधात् वृत्तिसमानार्थ वाक्यस्यैव विग्रहत्वात्. अन्यथा तस्मात् शक्तिनिर्णयो न स्यात्. न अन्त्यः राजसम्बन्धरूपपुरुषः इत्यन्वय प्रसङ्गात्. अन्योपि दोषः उच्यते व्यपेक्षा पक्षे. किञ्च राजपुरुषादौ राजपदादेः सम्बन्धिनी सम्बन्धेवा लक्षणा स्वीक्रियते. राजन् शब्दस्य राजसम्बन्धिनी लक्षणा इति पूर्वम् उक्तम्. इदानीं संशयः जायते. राजसम्बन्धिनी वा लक्षणा स्वीक्रियते, राजसम्बन्धे वा लक्षणा स्वीक्रियते इति. राजसम्बन्धिनी लक्षणा स्वीक्रियते, राजसम्बन्धे वा लक्षणा स्वीक्रियते इति. तदानीं तत्र न आद्यः इत्युच्यते. आद्यः राजसम्बन्धिनी लक्षणा स्वीक्रियते इति वक्तुं न शक्यते. कुतः? राज्ञः पुरुषः इति विवरणविरोधात्. राज्ञः पुरुषः इति विग्रहवाक्यं, विवरणवाक्यं. तत्र राज्ञः पुरुषः इत्यत्र पदे शक्तिः, तथा च राजसम्बन्धवान् पुरुषः, राजसम्बन्धवान् पुरुषः इत्यर्थो वक्तव्यः. राज्ञः पुरुषः इत्यस्मात् राजसम्बन्धवान् पुरुषः इत्येतादृशार्थः न सिद्ध्यति. अन्य तत्र दोषः अनेन रूपेण उच्यते. विग्रहवाक्येन यस्य अर्थस्य बोधः तादृशबोध एव
समासेन वृत्तिना अपि वक्तव्यमिति। विग्रहवाक्येन कीदृशस्य अर्थस्य लाभः तादृश अर्थ एव कुत्रापि आवश्यकः, समासेऽपि वृत्तावपि आवश्यकः। अत्र लक्षणस्वीकारात् राजसम्बन्धाभिन्नः इत्यादि राजसम्बन्ध अभिन्नवः राजसम्बन्ध्य अभिन्न पुरुषः इत्याद्यर्थः उच्यते। तादृश अर्थः राज्ञः पुरुषः इति विग्रहवाक्यात् न सिद्ध्यति। वृत्तिसमानार्थ वाक्यस्यैव विग्रहत्वात्। अन्यथा तस्मात् शक्तिनिर्णयो न स्यात्। अन्यथा यदि विग्रहवाक्यस्य भिन्नः अर्थः समासस्य वृत्तेः भिन्नः अर्थः तर्हि समासात् शक्तिग्रहः न स्यात् इति। अथ द्वितीयमपि न सम्भवति। न अन्त्यः इत्युक्तौ सम्बन्धे लक्षणा, सम्बन्धिनी लक्षणा इति पूर्वम् उक्तं, तन्न युक्तम्। एवं तर्हि सम्बन्धे लक्षणा अस्तु। सम्बन्धे लक्षणा इति वक्तुं न शक्यते। सम्बन्धे लक्षणा स्वीकारे राजसम्बन्धरूपः पुरुषः, राजसम्बन्धरूपः पुरुषः राजसम्बन्धरूपः, राजसम्बन्ध अभिन्नः न भवति। पुरुषः राजसम्बन्ध अभिन्नवान् एव भवति, न तु राजसम्बन्ध अभिन्नः भवति, राजसम्बन्धरूपः न भवति। अतः तत्र लक्षणस्वीकारे राजन् शब्दस्य राजसम्बन्धे लक्षणस्वीकारः इत्युक्तौ सम्बन्धिनी लक्षणस्वीकारः न युक्तः, सम्बन्धे लक्षणस्वीकारोऽपि न युक्तः, अतः लक्षणेव युक्तः। कुत्रापि लक्षणा न सम्भवति तर्हि लक्षणेव अयुक्तः इति जातम्। एवं लक्षणया शक्तिरस्तु। समासस्य शक्तिः मास्तु, खडगयोरेव शक्तिः। तत्र खडगे लक्षणा स्वीक्रियते। यदुक्तं तन्न उपपन्नं भवतीत्यायातम्।